ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्विदं ब्रह्मासि त्वं साक्षात्मासि नित्यं ऋतं वश्मि सत्यं वश्मि अवा त्वं माम् अवा वक्तारम् अवा श्रोतारम् अवा दत्तारम् अवा धातारम् अवा नुच्छानम् अवा शिष्यम् अवा पश्चात्तत् अवा पुरास्तात् अवोत्तरत्तत् अवा दक्षिणात्तत् अवा चोर्ध्वात्तत् अवा धरत्तत् सर्वतो मां पायि पायि समन्तात् त्वं वाङ्मयास्त्वं चिन्मया त्वं आनन्दमयास्त्वं ब्रह्ममया त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जयते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरपो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणात्रयातीता त्वं देहात्रयातीता त्वं कालत्रयातीता त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मका त्वं योगिनो जयन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रास्त्वं इन्द्रास्त्वं अग्निस्त्वं वायुस्त्वं सूर्यास्त्वं चन्द्रमास्त्वं ब्रह्मा भूर्भुवस्वरों घनदिं पूर्वमुच्चार्य वर्णदिं तदनन्तरम् अनुस्वरा परातरम् अर्धेन्दुलासितं तरेण रुद्धम् एतत् तव मनुस्वरूपं गखर पूर्वरूपम् अकरो मध्यमरूपम् अनुस्वराशन्त्यरूपम् बिन्दुरुत्तररूपम् नदासन्दनं सनिधासन्धि सैषा गणेशविद्या गणकऋषिः निःसृद्गायत्री छन्दः गणपतिर्देवता ओम गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्रतं मुचध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तावसासं रक्तगन्धानुलिप्तंगं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरा नमो व्रतपतये नमो घनपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवासुताय श्रीवरदामूर्तये नमः साक्षात् श्री आदिशक्ति माताजी श्री निर्मला देव्यै नमो नमः।